संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने माहेश्वर सूत्रों को जाना, फिर प्रत्याहार के बारे में भी जानकारी प्राप्त कर रहे थे। इस पाठ में प्रत्याहार के बारे में और भी जानकारी प्राप्त करेंगे। भवतां सर्वेषां स्वागतम्। प्राक्तनपाठे प्रत्याहारविषयं प्रस्तुतवान्। प्रत्याहारमेव किञ्चित् विस्तरेण इदानीं निरूपयामि। अत्र अनेन वर्णेन सह उच्चारितः अकारः अट् इति पदस्वरूपं प्राप्नोति इति उक्तम्। इदं तु मया बोधितं, किन्तु पाणिनिः अस्मिन् विषये किम् आह? सः कथं बोधितवान्? सः आदौ इदं बोधयति, चतुर्दशसु अपि सूत्रेषु विद्यमानानाम् अन्ते विद्यमानानां व्यञ्जनानाम् इत्संज्ञा अस्ति इति। परिशीलयन्तु। अत्र चतुर्दशसु अपि सूत्रेषु अन्ते व्यञ्जनानि एव सन्ति, स्वराः न सन्ति। एतेषां चतुर्दशानामपि वर्णानाम् इत्तिति काचन संज्ञा। संज्ञा इत्यनेन किं बोध्यते इति कदाचित् अस्माकं सन्देहः भवति। नाम्ना कश्चित् रामकृष्णः इति भवति, तस्य पुरुषस्य नाम रामकृष्णः इति। तेन शब्देन तम् आह्वयन्ति। एवं च संज्ञायाः प्रयोजनं किम् इति चेत् व्यवहारः प्रयोजनं। तथैव अत्रापि पाणिनिः इत्संज्ञां विधत्ते आदौ, ततः इत्संज्ञामेव स्वीकृत्य किञ्चित् कार्यं करोति। एवं समग्रे व्याकरणे अस्माभिः स्मरणीयं। यदि काचन संज्ञा भवति चेत् पुनः इमामेव संज्ञां स्वीकृत्य किञ्चित् कार्यं करोति पाणिनिः इति सदापि स्मरणीयं। यदा संज्ञां विधत्ते अस्य पुनः कः अर्थः इति पुनः पुनः प्रश्नः करणीयः एव न भवति। सः निश्चयेव भवेत्, इमामेव संज्ञां स्वीकृत्य पुनः सः कार्यं करोति इति। प्रथमं सः इत्संज्ञां विधत्ते हलन्त्यम् इति सूत्रेण। अनन्तरं सः बोधयति, अन्ते विद्यमानः यः इद्वर्णः, तेन इद्वर्णेन सह उच्चारितः आदिमः वर्णः मध्ये स्थितानां वर्णानां स्वस्य च बोधको भवति। पुनरपि कथयामि। अत्र इत्संज्ञा अस्ति लकारस्य, तेन वर्णेन सह आदिमः अयम् अकारः उच्चार्यते, तदा किं पदं सिद्धं भवति? अल् इति पदं सिद्धं भवति। एवं तर्हि इदम् अल् पदं किं बोधयति इति पाणिनिः आदिरन्तेन सहेता इति सूत्रेण स्पष्टीकरोति। इदम् अल् इति पदं मध्ये स्थितानां वर्णानां बोधकं, तथैव स्वस्य नाम अकारस्यापि बोधकम् इति तस्य सूत्रस्य अर्थः। अत्र किञ्चिदिव ज्ञातव्यम्, अन्तिमवर्णस्य बोधकम् इदं न। अल् इति यदि कथयामः तदा लकारमपि तत्पदं न बोधयति। अतः सर्वत्र प्रत्याहारे अन्तिमं वर्णं विहाय अन्येषां सर्वेषामपि वर्णानां ग्रहणं भवति इति मनसि धारणीयम्। अपरः अपि अंशः अस्ति। आदिमः वर्णः नाम कः इति सन्देहः भवति।
सूत्रस्य आदौ अत्र अकारः अस्ति, अत्र ऋकारः अस्ति, अत्र एकारः अस्ति, अत्र ककारः अस्ति। अस्माभिः इन् इत्यपि प्रत्याहारः क्रियते, किन्तु अयम् इकारः सूत्रस्य आदौ नास्ति। अतः अन्तेन इद्वर्णेन सहितः आदिः मध्यगानां स्वस्य च बोधकः इति खलु उच्यते। अस्य आदित्वं कथम् इति सन्देहः भवति। किन्तु अत्र आदिः नाम सूत्रस्य आदावेव वर्णः भवेदिति पाणिनिः अपि न आह। आदित्वेन अस्माकं या विवक्षा भवति, आदित्वेन यस्य वर्णस्य ग्रहणं भवतु इति विवक्षा भवति, स एव अत्र आदित्वेन गृह्यते। अतः सूत्रस्य आदावेव सः वर्णः भवेदिति नियमः नास्ति। अतः सूत्रमध्ये स्थितान् वर्णानपि आदित्वेन स्वीकृत्य वयं प्रत्याहारं कर्तुं शक्नुमः। अतएव अत्र पश्यन्तु, हयवरट् इति सूत्रे द्वितीयः यकारः, किन्तु यण् इति प्रत्याहारः क्रियते अस्माभिः। तथैव इन् प्रत्याहारः क्रियते। एवं मध्ये स्थितान् वर्णान् अपि स्वीकृत्य वयं प्रत्याहारं कुर्मः, किन्तु तदा तस्य वर्णस्य आदित्वेन विवक्षा अस्ति। इदम् आदिरन्तेन सहेता इति सूत्रेण पाणिनिः बोधितवान्। पुनः अपरापि शङ्का अत्र जागर्ति। अच्चिति प्रत्याहारः कृतः, तदा अत्र नकारः अस्ति, अत्र ककारः अस्ति, अत्र नकारः अपि अस्ति। तेषामपि ग्रहणम् अस्ति उत न? आदौ तु मया उक्तम्, अत्र अन्ते विद्यमानस्य चकारस्य ग्रहणं न। प्रत्याहारे यः अन्तिमः वर्णः भवति तस्य वर्णस्य ग्रहणं न इति उक्तं। किन्तु इदानीम् अच् प्रत्याहारे एते त्रयः वर्णाः अपि प्रविष्टाः सन्ति, तेषां ग्रहणम् अस्ति उत न इति सन्देहः भवति वा न वा? किन्तु तेषामपि ग्रहणं नास्ति। कुतः? एतेषाम् इत्संज्ञायाः सत्वात् तेषां ग्रहणं न। इत्संज्ञा यदा भवति तस्य लोपो भवति इति वैयाकरणानां सिद्धान्तः। स च विस्तरेण वक्तव्यो भवति, किन्तु इदं स्वीक्रियताम्। प्रत्याहारः यदा आश्रीयते तदा चतुर्दशानामपि सूत्राणाम् अन्ते विद्यमानानां व्यञ्जनानां ग्रहणं नास्ति इति। इदानीम् अहं प्रत्याहारबोधकं पदं कथयामि, तदा तत्र के वर्णाः प्रविष्टा भवन्ति इति स्पष्टं भवन्तः कथयन्तु। इदानीम् आदौ भवान् कथयतु। इदानीम् अण् इति पदमस्ति, इदञ्च अण् पदं किं बोधयति? अ इ उ इति अण् पदं बोधयति। इदं तु अस्ति पदम् अच्। इदानीम् अच् इति पदं कान् वर्णान् बोधयति? अ इ उ ऋ लृ ए ओ ऐ औ इत्येते वर्णाः अन्तर्भवन्ति। साधु। इदानीम् एच् इति प्रत्याहारः अस्ति। एच् इति प्रत्याहारः, अत्र एच् के वर्णाः? ए ओ ऐ औ इति वर्णाः अन्तर्भवन्ति। जश् इति प्रत्याहारः, अत्र पश्यन्तु, जभै ज शकारः, जश् इति प्रत्याहारः। जश् इति प्रत्याहारः ज ब ग ड द इत्येतान् वर्णान् बोधयति। समीचीनम्। इदानीं यम् इति प्रत्याहारः, अत्र किञ्चित् पश्यन्तु। यम् इति, अत्र यकारः अस्ति, अत्र मकारः अस्ति। इदानीं यम् प्रत्याहारे के वर्णाः अन्तर्भवन्ति? य व र ल न म ङ न न इत्येते वर्णाः अन्तर्भवन्ति। इदानीं हश्, अत्र परिशीलयतु, अत्र
हकारः अस्ति, अत्र शकारः अस्ति, बहवः वर्णाः सन्ति. भवान् कथयतु. अत्र ह य व र ल ङ म ङ न न झ भ घ ढ झ ज ब ग ड द इत्येताः वर्णाः अन्तर्भवन्ति. वर्णशब्दः पुल्लिङ्गे, अक्षरशब्दः नपुंसकलिङ्गे. अक्षरम् अक्षरे अक्षराणि, वर्णः वर्णौ वर्णाः इति. इदानीं खर् कथयतु. खर् अत्र खकारः अस्ति, अत्र रेफः अस्ति. खर् प्रत्याहारे ख फ छ ठ थ च ट थ क प श ष स इत्यादि वर्णाः अन्तर्भवन्ति. अयं प्रत्याहारः अस्ति. अत्र के वर्णाः अन्तर्भवन्ति इति अहं न पृच्छामि. यतः इतः आरभ्य एतावत्पर्यन्तं ये वर्णाः सन्ति ते सर्वेपि वर्णाः अत्र अन्तर्भूताः सन्ति. इतोपि यदि बहवः वर्णाः तत्र अन्तर्भावनीयाः तदा अयं प्रत्याहारः वक्तव्यः. कः प्रत्याहारः? तदा सर्वे वर्णाः तत्र सङ्गृहीताः भवन्ति. एतादृशः उपायः केनापि पूर्वं न दर्शितः. समग्रान् वर्णान् बोधयितुं सः एकमेव पदं प्रयुङ्क्ते अल् इति. एवम् अत्र प्रत्याहारः पाणिनिना दर्शितः. अब आप लोगों ने स्पष्ट रूप से जान लिया कि प्रत्याहार क्या होता है. अण, अट आदि प्रत्याहारों में जो वर्ण होता है उन्हें आप स्वयं जान सकते हैं. अत्र कापि शङ्का नास्ति. इदानीं पूर्वं मया उक्तं यदा संज्ञा भवति तामेव संज्ञाम् अन्यत्र पाणिनिः उपयुङ्क्ते इति. अण् इति प्रत्याहारः, हस् इति प्रत्याहारः. नाम हस्यपि काचन संज्ञा, अण्णपि काचन संज्ञा. संज्ञा नाम किञ्चित् विवृणोमि. इदानीं भवतः नाम मुरलीकृष्णः. मुरलीकृष्णः. एषः मुरलीकृष्णः. मुरलीकृष्णा इति अहम् आह्वयामि. मुरलीकृष्णा इति शब्दरूपेण अस्ति. मुरलीकृष्णशब्दः इदानीं कं बोधयति? एतां व्यक्तिं बोधयति. अतः मुरलीकृष्णा इति शब्दस्य अर्थः एषः. नाम मुरलीकृष्णः इति संज्ञा, एषा व्यक्तिः अर्थः. संज्ञी इति अस्माभिः उच्यते वैयाकरणैः. संज्ञा संज्ञी. अतः सदापि इदं स्मरणीयं. संज्ञा संज्ञी. इदानीम् अन्निति संज्ञा भवति चेत् अत्र संज्ञी कः? कोऽपि वक्तुं पारयति वा? अन्निति संज्ञा. पुनः अपि अहं स्मारयामि. मुरलीकृष्णः इति संज्ञाशब्दः. एषा व्यक्तिः संज्ञित्वेन व्यवह्रियते. इदानीम् अन्निति संज्ञा इति चेत् अत्र संज्ञी कः? अ इ उ वर्णाः. अ इ उ इत्येते वर्णाः अत्र संज्ञिनः. यदि एकवचनेन वक्तव्यं वर्णानां समुदायः संज्ञी. अन्निति संज्ञा, अ इ उ इत्येतेषां वर्णानां समुदायः अत्र संज्ञी. अयं विषयः गृहीतः. संज्ञा संज्ञी इति. संज्ञामेव अन्यत्र उपयुङ्क्ते पाणिनिः इति. अतः एषापि संज्ञा. एवं तर्हि एतां संज्ञाम् उपयुज्य पाणिनिः कीदृशं लाभं प्राप्तवान् इति चेत् प्राक्तनपाठे मया एकं दीर्घं वाक्यम् उक्तमासीत्. तत् पुनः स्मारयामि.
यण् सन्धेः नियमः मया तदा उक्तः। कोऽयं नियमः? ई ई उ ऊ रू रू लृ इत्येतेभ्यः वर्णेभ्यः अ आ ई ई उ ऊ रू रू लृ ए ऐ ओ औ इत्येतेषु वर्णेषु परेषु इकारस्य ईकारस्य वा यकारः, उकारस्य ऊकारस्य वा वकारः, ऋकारस्य रूकारस्य वा रेफः, लृकारस्य लकारः आदेशः भवति इति यण् सन्धेः नियमः उक्तः। इदानीम् इमां संज्ञामेव स्वीकृत्य पाणिनिः एकं सूत्रं रचयामास। इको यणचि। इकः यण् अचि। अत्र त्रयः प्रत्याहाराः सन्ति। इक् इति प्रत्याहारः, यण् इति प्रत्याहारः, अचि इति प्रत्याहारः। एते त्रयः अत्र प्रत्याहाराः सन्ति। इक् इदानीम् इक् अस्ति। इक् इक् नाम इ उ रू लृ इत्येतेषां स्थाने अचि ऐउ ऋलु एवो ऐयौ इत्येतेषु वर्णेषु परेषु यण् यण् अत्र अस्ति। य व र ल इत्येते वर्णाः यथासङ्ख्यम् आदिष्टा भवन्ति इति अर्थः संगृहीतः। योऽयं दीर्घतमः नियमः, दीर्घतमा पंक्तिः, दीर्घतमः नियमः न, दीर्घतमा पंक्तिः मया पूर्वम् उच्चारिता। सा पंक्तिः इदानीम् उच्चारणीया नास्ति। केवलम् इकः यण् अचि इति त्रिभिः एव पदैः समस्तम् अर्थं भगवान् पाणिनिः संजग्राह। अतः प्रत्याहारस्य प्रयोजनम् अस्मिन् सूत्रे दृश्यते। यदा यण् सन्धिः विस्तरेण कथ्यते तदा कथम् एते अर्थाः लब्धाः इति तदा निरूप्यते। अब आप लोगों के समझ में आ गया होगा कि प्रत्याहारों का प्रयोजन क्या है। प्रत्याहार ऐसी एक व्यवस्था है जिसके आधार पर अति संक्षिप्त रूप में बहुत सारे वर्ण कहे जा सकते हैं। अत्र सूत्रेषु सर्वे वर्णाः सकृदेव उपदिष्टाः, किन्तु हकारः द्विवारम् उपदिष्टः। किमर्थम्? इयं शङ्का जागर्ति। येषु सूत्रेषु सर्वे वर्णाः सकृदेव उपदिष्टाः। हकारः हयवर् सूत्रेऽपि श्रूयते, हल् सूत्रेऽपि श्रूयते। पाणिनिः हस्यिति प्रत्याहारमपि कृतवान्। सूत्रमस्ति हसि च इति। तथैव शल् इति प्रत्याहारमपि कृतवान्। शल इगुपधादनिटक्सः इति। परिशीलयन्तु। हस् प्रत्याहारे एषः एकेव हकारः उपदिष्टः भवति। यदा शल् प्रत्याहारः क्रियते तदा एषः हकारः प्रविष्टः भवति। अस्मिन् प्रत्याहारेऽपि हकारः अपेक्षितः। यदि अत्र हकारः न स्यात् तदा शल् प्रत्याहारे हकारस्य ग्रहणं न स्यात्। यदि अत्र हकारः न उच्चार्यते तदा हस् प्रत्याहारं कर्तुमेव न शक्नोति सः। यश्चित्तेव सः प्रत्याहारं कुर्यात् तदा हसिचा इति सूत्रं कर्तुं सः न पारयति। यशिचा इति सः सूत्रं कुर्यात्। इष्टसिद्धिः न भवति। रामो हसति इति न भवति। अयं प्रौढः विचारः, किन्तु एवं प्रयोजनमस्ति हकारस्य इति कृत्वा अत्र द्विवारं हकारः उपदिष्टः। इति सूत्रे नकारः अस्ति, लण् इति सूत्रे अपि नकारः अस्ति। अत्र प्रत्याहारे सन्देहः भवति खलु? यथा वर्णेषु हकारः दुरुपात्तः
तथैव इत्संज्ञावरणेषु अपि नकारः द्विवारम् उपात्तः तदा अण् प्रत्याहारे सन्देहः भवति। अण् अनेन नकारेण यदि उच्चार्यते तदा अ इ उ इति तीन् वर्णान् बोधयति। यदि अनेन नकारेण अयम् अकारः उच्चार्यते तदा अत्र स्थितान् सर्वानपि वर्णान् बोधयति। अतः अण् प्रत्याहारे सन्देहः भवति। इन् प्रत्याहारेपि सन्देहः भवति। यदि अत्रत्येन नकारेण इकारः उच्चार्यते तदा इन् प्रत्याहारः वर्णद्वयमेव बोधयति इ उ इति। यदि अनेन नकारेण अयम् इकारः उच्चार्यते अत्र स्थितान् सर्वान् वर्णान् सः बोधयेत् इति सन्देहः अस्ति। किन्तु उन् इति प्रत्याहारः पाणिनिना न आश्रितः, अतः सन्देहस्य प्रश्ने एव नास्ति। अतः अण् प्रत्याहारे इन् प्रत्याहारे च सन्देहः भवति। किन्तु वैयाकरणैः अत्र सिद्धान्तः कृतः। अण् प्रत्याहारः यत्र यत्र श्रूयते तत्र सर्वत्रापि अनेन नकारेणैव पूर्वेणैव नकारेण प्रत्याहारः आश्रितः इति। यत्र इन् प्रत्याहारस्य श्रवणं भवति तत्र परेणैव नकारेण प्रत्याहारः पाणिनिना आश्रितः। किन्तु अणित्सवर्णस्य च प्रत्ययः इति सूत्रमस्ति। तस्मिन् सूत्रे यः अण् श्रुतः भवति तत्र तु परेणैव नकारेण प्रत्याहारः आश्रितः। अतः इन् प्रत्याहारे सन्देहः नास्ति, परेणैव नकारेण प्रत्याहारः आश्रितः पाणिनिना इति। अण् प्रत्याहारेपि सन्देहः नास्ति, पूर्वेणैव नकारेण प्रत्याहारः आश्रितः इति। केवलम् अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रे परेण नकारेण प्रत्याहारः आश्रितः। अतः एषः निर्णयः वैयाकरणकुले प्रसिद्धः एव अस्ति। इतोपि यद्वक्तव्यमस्ति तत् अग्रिमपाठे विचारयामः। प्रत्यहं प्रत्यवेक्षेता नरश्चरितम् आत्मनः किं नु मे पशुभिस्तुल्यं किं नु सत्पुरुषैरिति किं नु सत्पुरुषैरिति प्रत्यहं प्रत्यवेक्षेता नरश्चरितम् आत्मनः किं नु मे पशुभिस्तुल्यं किं नु सत्पुरुषैरिति किं नु सत्पुरुषैरिति। सर्वोपि मानवः प्रतिदिनमपि आत्मनः चरितम् आचारं व्यवहारं च परिशीलयेत्। कथं परिशीलयेत्? सज्जनाः सन्ति, ते परोपकारार्थं समाजहितार्थं च प्रवर्तन्ते।
एषः सज्जनानां स्वभावः चरितञ्च तेषां। पशवः सन्ति, पशवः प्रतिदिनं तृणादिकं चरन्ति, शयनं कुर्वन्ति, एतत् पशूनां चरितम्। अतः परिशीलनसमये किं पशुचरितेन तुल्यम् अस्ति मम चरितम् उत सज्जनचरितेन तुल्यम् अस्ति मम चरितम् इति प्रतिदिनं यदि परिशीलयति सः उपरि उपरि गच्छति, उपरि स्थाने अपि तिष्ठति। सुभाषित का अर्थ: प्रत्येक व्यक्ति को प्रतिदिन आत्मावलोकन करना चाहिए कि उसका कौन सा व्यवहार पशु के समान है और कौन सा सज्जनों के समान है। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे।